ईपीजी पाठशालायां तत्र भवतां समेषां स्वागतम्। अहं प्रभाकर प्रसादः श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे सर्वदर्शन विभागे सहायकाचार्यः। पत्रस्य संख्या 12। पत्रस्य विषयः मानवीयोदयः। अद्य पाठस्य विषयः अभावपदार्थविवेचनं। पंचैव पदार्था इति निगमनञ्च। मानवीयोदय ग्रन्थे द्वितीय भागे पदार्थानां विवेचनं कृतं। तत्र पंचपदार्थाः स्वीकृताः: द्रव्यं, गुणः, कर्म, सामान्यम् इति चत्वारः भावपदार्थाः। अभावः एकः पदार्थः। अभावस्य भावप्रतियोगिकत्वात् आदौ भावपदार्थः निरूपितः, तदनन्तरम् अभावपदार्थः निरूप्यते। अभावपदार्थस्य विचारः अत्र क्रियते। अभावस्य किं लक्षणम्, अभावविषये भाट्टानां किं मतं, प्राभाकराणां किं मतम् इति विविच्य क्रमशः अभावपदार्थः सर्वैः स्वीकार्यः। अन्यथा वस्तूनां साङ्कर्यं स्यात्। यतः क्षीरं दधि नास्ति, दधि क्षीरं नास्ति, अनयोर्भेदः स्फुटो भवति। अभावपदार्थस्य अभावे तत्र भेदः न सिद्ध्येत्। अतः अभावपदार्थः स्वीकर्तव्यः इति कथ्यते। तदनन्तरं पञ्चैव पदार्थाः इति निगमनं क्रियते। यतः केचन वैशेषिकाः षड्भावपदार्थाः अभावपदार्थेन सह सप्तपदार्थाः इति वदन्ति। नैयायिकाः षोडशपदार्थाः इति वदन्ति। एवं सांख्याः 25 तत्त्वानि इति वदन्ति। योगिनश्च 26 तत्त्वानि इति वदन्ति। एवं अद्वैतवेदान्तिनः दृग् दृश्यम् इति पदार्थद्वयमेव अस्ति इति वदन्ति। अतः पदार्थानां संख्याविषये मतभेदस्य सत्त्वात् अत्र पञ्चैव पदार्थाः इति प्रतिपाद्यते। तदनन्तरम् अस्य समग्रस्य विषयस्य बौद्धानाम् आक्षेपो भवति। सर्वं शून्यमेव, किमपि वस्तुजातं नास्त्येव, तर्हि पदार्थानां तद्विभागस्य वा विचारस्य काकदन्तपरीक्षावत् निष्प्रयोजनत्वात् विचार एव न कर्तव्यः इति। तदर्थं ग्रन्थकारे अत्र महता प्रयत्नेन प्रपञ्चोऽयं सत्यः न तु मिथ्याभूतः। यतः मीमांसादर्शनं धर्मविचारार्थं प्रवृत्तं। प्रपञ्चस्य सत्यत्वे वेदोक्तस्य कर्मणः तत्फलस्य च विचारः व्यर्थः स्यात्। समग्रस्य मीमांसावृत्तान्तस्यैव दत्ततिलाञ्जलिः स्यात्। अतः अत्र महता प्रबन्धेन प्रपञ्चः सत्यः इति प्रतिपाद्यते। तदर्थं बौद्धानां चतुर्णां वादानां खण्डनं क्रियते। बौद्धाः चत्वारः: मुख्यो माध्यमिको विवर्तमखिलं शून्यस्य मेने जगत्, योगा च अरमत एतु सन्ति मतयः, तासां विवर्तोऽखिलः। अर्थोऽस्ति क्षणिकस्त्वसावनिमितो बुद्धेति सौत्रान्तिकः, प्रत्यक्षं क्षणभङ्गुरञ्च सकलं वैभाषिको भाषते इति बौद्धानां चातुर्विध्यं। तत्र माध्यमिकाः जगत्शून्यमेव, अर्थात् किमपि नास्ति इति वदति। तदनन्तरं योगाचाराः बाह्यं वस्तुजातं किमपि नास्ति, ज्ञानं तु अस्ति, परन्तु ज्ञानं क्षणिकं, ज्ञानधाराः निरन्तरं प्रवहति इति योगाचाराः मन्यन्ते। वैभाषिकाः जगतः
सत्यत्वं स्वीकुर्वन्ति, प्रत्यक्षत्वमपि स्वीकुर्वन्ति। सौत्रान्तिकाश्च बाह्यस्य विषयस्य अनुमेयत्वं वदन्ति। अत्र सर्वेषां बौद्धानाम् इदमेकं सामान्यं, सर्वं क्षणिकं। क्षणिकमित्यत्र भेदो नास्ति। सर्वे बौद्धाः सर्वं पदार्थजातं क्षणिकमित्येव स्वीकुर्वन्त्येव। अतः अत्र क्षणिकत्वस्य खण्डनं क्रियते। क्षणिकत्वखण्डनेन अन्येषां खण्डनं स्वतः एव भवति। अतः प्रत्यभिज्ञया अत्र सोऽयं घटः इति प्रत्यभिज्ञया घटः स्थायीपदार्थः इति साध्यते। एवं बौद्धानां मतमपि अत्र सम्यक् खण्डितं। तदनन्तरम् अद्वैतिनां ब्रह्मेव सत्यं जगन्मिथ्या इत्यपि मतम् अत्र खण्ड्यते। यद्यपि भट्टाचार्यैः इत्याह नास्तिक्य निराकरिष्णुः आत्मास्थितां भाष्यकृतत्वयुक्त्या इति अत्र भाष्यकृद्भिः आत्मनः अस्तित्वमात्रमेव प्रतिपादितं। तस्य आत्मनः स्वरूपज्ञानं वेदान्तज्ञानेनैव भवति इति उत्तरमीमांसकैः यद् वेदान्तिभिः अद्वैतिभिः ब्रह्मेव सत्यं जगन्मिथ्या इति कथ्यते, तस्य स्वीकृतिः दत्ता इति प्रतीयते। परन्तु प्रकृते कर्मविचारस्य प्रकृतत्वात् जगतः सत्यत्वं प्रतिपाद्यते। अतः अत्र अद्वैतमतस्यापि खण्डनं कृतम्। इदानीं तत्र क्रमशः अभावपदार्थस्य लक्षणपूर्वकं विवेचनं क्रियते। अभावोऽपि प्रमाणाभावो नास्ति इत्यस्यार्थस्य असन्निकृष्टस्य इति भाष्यवचनात् नास्तीति प्रतीतिविषयो भावः इति अभावलक्षणं सम्पद्यते। अभावाक्यमिदं वस्तु अनुपलब्धिप्रमाणेन ज्ञायते। उक्तञ्च वार्तिककारैः प्रमाणपञ्चकं यत्र वस्तुरूपेण वेद्यते वस्तुसत्तावबोधार्थं तत्राभावप्रमाणता। सर्वं वस्तु सरसदात्मना द्विविधं। तद्यदा यत्र सद्रूपेण वर्तते अर्थात् घटादिरूपेण तत्तदा प्रत्यक्षादिभिः पञ्चप्रमाणैरस्तीति प्रतीयते। यत्र तु असद्रूपेण वर्तते अर्थात् पटाभावः घटाभावः इत्यादिरूपेण तत्तदा अनुपलब्धिरूपेण गम्यते। अथवा षष्ठप्रमाणविज्ञेयः अभावः इत्यपि अभावलक्षणं वक्तुं शक्यते। षष्ठप्रमाणञ्च अनुपलब्धिप्रमाणम्, अनुपलब्धिप्रमाणञ्च अभावस्यैव बोधकमतः लक्षणमिदं निर्दुष्टम्। उक्तञ्च षष्ठप्रमाणविज्ञेयः पदार्थो भाव उच्यते। यद्यस्ति दृश्यं तर्हि दृश्येत परन्तु न दृश्यते इत्याकारकं योग्यदृश्यादर्शनं दृश्याभावं बोधयति। अतः दृश्यादर्शनगम्यं वस्तु अभावाख्यमेव अस्ति इति लक्षणमिदं संगच्छते। अभावभेदाः अभावश्चतुर्विधः। प्रागभावः, प्रध्वंसाभावः, अत्यन्ताभावः, अन्योन्याभावश्चेति। अत्र प्रागभावः, प्रध्वंसाभावः, अत्यन्ताभावः इत्यभावत्रयं संसर्गाभावपदेन व्यपदिश्यते। अतः अभावो द्विविधः इत्यपि वक्तुं शक्यते। संसर्गाभावः, अन्योन्याभावश्चेति। उक्तञ्च प्रागभावादिभेदेन चतुर्थैव विभागवान्। तत्र क्षीरे यो दध्यभावः प्रागभावः, उत्पत्तेः प्राग् यः अभावः स प्रागभावः। अनादिशान्तः प्रागभावः इति प्रागभावस्य लक्षणं। दध्निपयसाभावः प्रध्वंसाभावः, उत्पत्त्यनन्तरं यो अभावः स प्रध्वंसाभावः। साद्यनन्तः प्रध्वंसः। शशे शृङ्गादिरूपेण यो अभावः सो अत्यन्ताभावः। त्रैकालिकाभावः अत्यन्ताभावः। गव्योऽश्वाभावः सो अन्योन्याभावः। तादात्म्यसम्बन्धावच्छिन्नप्रतियोगिताकः भावः अन्योन्याभावः। उक्तञ्च क्षीरे दध्यादियन्नास्ति प्रागभावः स उच्यते। नास्ति तापयसो दध्ने प्रध्वंसाभावलक्षणं। गव्योऽश्वाद्यभावस्तो सोऽन्योन्याभावोच्यते। शिरसोऽवयवा निम्ना वृद्धिकाठिन्यवर्जिताः। शशे शृङ्गादिरूपेण सोऽत्यन्ताभावोच्यते। वस्त्वसङ्करसिद्धिः अभावपदार्थस्य स्वीकारस्य प्रयोजनम्। क्षीरं दधि नास्ति, दधि च क्षीरं नास्ति। यदा क्षीरे दध्नः भावः दध्नि च क्षीरस्य भावः इति दधिक्षीरयोः असाङ्कर्यम् अभावाख्यस्य प्रमेयस्य स्वीकारे एव भवति। अस्त्यतः अभाववस्तु अतिरिक्तम् इति स्वीकारः
प्रयोजनवानेव। उक्तञ्च क्षीरे दधि भवेदेवं दध्नि क्षीरं घटे पटः शशे शृङ्गं पृथिव्यादौ चैतन्यं मूर्तिरात्मनि अप्सुगन्धो रथस्याग्नौ वायौ रूपेण तौ सह व्योम्नि संस्पर्शिता ते च न चेदस्य प्रमाणता इति। अतः अभावाक्यं वस्तु चतुर्विधमिति स्वीकार्यं। मानवीयोदये प्रकारान्तरेण उक्तं क्षीरे यो दध्यभावः स हि अनिगदितः प्रागभावप्रवीणैः प्रध्वंसाभावमाहुर्धदनितो पयसो भावमाचार्यपादाः अत्यन्ताभावसंज्ञो भवति हि पवनाद्येषु रूपाद्यभावः चान्योन्याभावमाशस्फुटेति तु घटाधौ पटत्वाद्यभावः इति। अभावभेदाः मानवीयोदये उक्ताः। अभावविषये प्राभाकराणां मतम् अभावः अधिकरणस्वरूपातिरिक्तो नास्ति। भूतले घटो नास्ति इति बुद्धिः भूतलमेव विषयीकरोति। दृश्यादर्शनं योग्यानुपलब्धिरूपं प्रमाणम् अभाववस्तुबोधकम् इति भाट्टमते स्वीक्रियते। अतः घटादेः प्रतीतौ घटादर्शनं ज्ञापकम् इति अभाववादिभिरपि स्वीक्रियते एव। तर्हि घटादर्शनातिरिक्तस्य अभावस्य स्वीकारः व्यर्थ एव। भूतले घटो नास्ति इत्यस्य भूतले घटो न दृश्यते इत्येवार्थः स्वीकार्यः। अतः भूतले घटो नास्ति इति बुद्धिः अभावाक्यं प्रमेयं नोपस्थापयते। प्राभाकरस्य मतस्य समीक्षणम्। अघटं भूतलं भूतले इह घटो नास्ति इति विशिष्टव्यवहाराः लौकिकैः वैदिकैश्च क्रियमाणाः सन्ति इति सर्वेषां प्रत्यक्षम्। तत् एते व्यवहाराः विशिष्टभूतलज्ञानाश्रिता इति अवश्यं स्वीकार्यम्। अन्यथा घटवद्भूतलेपि अघटं भूतलमिति व्यवहारापत्तिः। न च अघटं भूतलम् इत्यत्र भूतलमात्रं विषयत्वेन ग्रहणं भवति। घटवद्भूतलम् इत्यत्र तु घटविशिष्टस्य भूतलस्य ग्रहणं भवति इति विषयभेदः स्फुट एवेति वाच्यं। मातृशब्दस्यार्थः अभावतत्त्वस्य स्वीकारमन्त्रा निरूपयितुमेव न शक्यते। अत्र मातृशब्दस्य इतरव्यावर्तकस्य व्यावर्त्यं किमिति विवेचनीयं। भूतलातिरिक्तं किमपि स्वीक्रियते चेत् अभावस्य वस्तुत्वं स्वीकृतं स्यात्। मातृशब्दस्य भूतलादनतिरिक्तार्थत्वमिति चेत् अघटं भूतलं भूतलम् इति प्रतीत्योः वैलक्षण्यं न सिद्ध्येत। अतः भूतलम् अघटं भूतलं घटवद्भूतलम् इति सर्वैः अनुभूयमानस्य प्रतीतिभेदस्य उपपादनाय अभावपदार्थः स्वीकार्य एवेति युक्तम्। तार्किकाणां मते अभावपदार्थः। तार्किकापि अभावस्य वस्तुत्वं स्वीकुर्वन्ति। भावभिन्नत्वम् अभावत्वं भावत्वञ्च समवाय स्वसमवायि समवेतान्यतरसम्बन्धेन सत्तावत्वम् अभावत्वम् अखण्डोपाधि इत्यपि तार्किकाः केचन स्वीकुर्वन्ति। अभावस्य प्रागभावादिभेदेन चातुर्विध्यं स्वीकुर्वन्ति। अभावस्य कारणत्वं कार्यत्वञ्च स्वीकुर्वन्ति। कार्यमात्रं प्रति प्रतिबन्धकाभावस्य कारणत्वं तार्किकाः वदन्ति। भावो यथा तथा अभावः कार्यवत् कारणं मतम् इत्युदयनाचार्यैः उक्तम्। अभावस्य वस्तुत्वे चातुर्विध्ये च भाट्ये स विरोधो नास्ति। परन्तु अभावस्य कारणत्वं यत् तार्किकैरुच्यते तद् भाट्यैः न स्वीक्रियते। अभावः प्रत्यक्षगम्य इति तार्किकाः तद्विषये भाट्यैः सह विरोधो अस्ति इति विवेकः। तदेवं तत्त्वम् अभावाख्यं भाट्टमते स्वीकृतं युक्तमित्याहत्य पञ्चैव पदार्थाः इति ग्रन्थे प्रतिपादितम्। एतद् दार्ढ्यार्थं दर्शनान्तरेषु कति पदार्थाः स्वीकृता इति विवेचनपूर्वकं तेषां पञ्चपदार्थेषु कथमन्तर्भावः इति वर्णितम्। प्राभाकरप्रस्थाने सम्मताः पदार्थाः। प्राभाकरमीमांसकाः द्रव्यं गुणः कर्म जातिः शक्तिः सादृश्यं संख्या समवाय इति अष्टौ पदार्थाः सन्ति इति स्वीकुर्वन्ति। अभावस्तु भावान्तरमेवेति तस्य पृथक् पदार्थत्वाभावात् अस्मिन् मते अष्टावेव पदार्थाः नातिरिक्ता इति स्वीकृतं। संयोगाश्रयत्वं विभागाश्रयत्वं परिमाणाश्रयत्वं वा द्रव्यत्वमिति द्रव्यलक्षणं। पृथिव्यप्तेजोवायुराकाशकालिकात्मनांसीति नवप्रकारकाणि द्रव्याणि तार्किकाणामिव अत्रापि स्वीकृतानि। गुणः निरवयो द्रव्यैकसमवेतः प्रातिस्विकरूपेण नित्यद्रव्यवृत्तिः संयोगविभागयोः अनपेक्ष्यतया अहेतुर्वा रूपरसगन्धस्पर्शशब्दपरिमाणपृथक्त्वसंयोगविभागपरत्वापरत्वगुरुत्वदवत्वस्नेहसंस्कारबुद्धिसुखदुःखेश्चाद्वेषप्रयत्नधर्माधर्माः इति त्रयोविंशतिगुणाः सन्ति।
संख्यायाः पदार्थान्तरत्वमिति तार्किकमताद् विशेषः। कर्म विभागसंयोगयोः अनपेक्षं कारणं कर्म। सामान्यं नित्यम् एकं प्रातिस्विकरूपेण अनित्यद्रव्येकसमवेतं सामान्यं। संख्या एकत्वादिप्रत्ययव्यवहारहेतुः तत्र एकत्वद्वित्वत्रित्वादयो व्यक्तयः जातिवत् सर्वत्र एकैकाः प्रतिभावं तासां भेदे प्रमाणाभावात्। समवायास्तु प्रतिभावं भिन्नाः तत्र एकत्वसमवायः एकाश्रयः तद्धर्मिमात्राश्रयः इत्यर्थः। स च नित्ये नित्यः अनित्ये भावहेतुजः अनित्यः आश्रयनाशादेव नश्यति। द्वित्वसमवायस्तु अनेकाश्रयः धर्मिद्वयाश्रयः इत्यर्थः। अपेक्षाबुद्धिजन्यत्वात् द्वित्वसमवायस्य सर्वदा अनित्यत्वमेव। अपेक्षाबुद्धिनाशात् नश्यति। अपेक्षाबुद्धिर्नाम महासंख्यावगत्यपेक्षासहितं तदाश्रयगत एकत्वसामर्थ्यज्ञानं। द्वित्वोत्पादिकायाः अपेक्षाबुद्धेरेकान्तरसहितम् एकत्वं विषयः। त्रित्वोत्पादिकायास्तु व्यक्तित्रयसहितम् एकत्वं विषयः। संख्येयं द्रव्यपदार्थेनान्तर्भूता परिमाणगुणाधारा भावात्। नापि गुणकर्मणोः गुणे कर्मणि च समवायात्। नापि सामान्ये अन्तर्भूता सामान्येपि समवायात्। नापि समवायेपि भावात्। नापि सादस्ये अन्तर्भूता सादस्यज्ञानविषयत्वाभावात्। नापि शक्तिपदार्थे प्रत्यक्षत्वात्। अतः संख्या पदार्थान्तरम्। संख्या च प्रत्यक्षद्रव्येषु प्रत्यक्षा गुणादिषु अनुमेयेति प्राभाकराणाम् आशयः। प्राभाकराः संख्यायाः पदार्थान्तरत्वम् एवं प्रतिपादयन्ति। शक्तिः सर्वभावानां कार्यानुमेया शक्तिः। यथा वह्नौ दाहानुकूला शक्तिः अनुमीयते मणिमन्त्रादिसमवहितेन वह्निना दाहो न जन्यते तद्रहितेन तु जन्यते। तत्र मणिमन्त्रादिना वह्नौ दाहानुकूला शक्तिर्नश्यते उत्तेजकेन मण्याद्यपसारणेन च सा शक्तिर्जन्यते इति स्वीक्रियते। इयं शक्तिः सर्वेषु भावेषु अस्ति इति पदार्थान्तरम् इत्येव स्वीक्रियते। सादृश्यं सादृश्यज्ञानात् सदृशविषयधीर उपमा तद्विषयत्वं सादृश्यं। सादृश्यमिदं सर्वभावेषु अस्ति सामान्येपि अस्ति। यथा घोत्वं नित्यं तथा अश्वत्वमपि इति प्रतीतेः। अतः पदार्थान्तरमिति स्वीकुर्वन्ति। समवायः अयुतसिद्धानाम् आधार्याधारभूतानां विशेषणविशेष्यभावदीहेतुः सम्बन्धः समवायः। सो अनुमेय एव। अत्र च अनुमानं समवायो अनुमेयः इन्द्रियसम्बन्धरहितत्वात् कर्मवत्। समवायश्च अनेकः। समवायिनोः एकस्य उभयोर्वा अनित्यत्वे अनित्यः नित्ययोस्तु नित्यः। अयुतसिद्धयोः सम्बन्धदीहेतुत्वात् गुणे संयोगे पदार्थान्तरेषु वा अनन्तर्भावात् पदार्थान्तरमित्येव स्वीक्रियते। तदेवं प्राभाकरमतेन अष्टौ पदार्थाः इति वर्णितम्। उक्तञ्च द्रव्यं गुणः कर्म च जातिशक्तिः सादृश्य संख्ये समवाययेते। अष्टौ पदार्था ह्यतान् विभज्य संक्षिप्य वक्ष्यामि गुरोर्मतेन। तार्किकाणां सम्मताः पदार्थाः। तार्किकाः द्रव्यं गुणः कर्म सामान्यं विशेषः समवायति षड्भावपदार्थान् अभावपदार्थेन सह मेलनेन सप्तपदार्थाः सन्ति इति वदन्ति। अत्र तार्किकपदेन न्यायवैशेषिकदर्शनयोर्ग्रहणं। तत्र न्यायदर्शनं प्रमाणनिरूपणप्रधानं प्रमाणप्रमेयादि षोडशपदार्थान् प्रतिपादयति। तदित्थं प्रमाणप्रमेयसंशयप्रयोजनदृष्टान्तसिद्धान्तावयवतर्कनिर्णयवादजल्पवितण्डा हेत्वाभासश्चल जातिनिग्रहस्थानानीति षोडशपदार्थाः। वैशेषिकदर्शनञ्च पदार्थनिरूपणप्रधानं पूर्वोक्तान् द्रव्यादि सप्तपदार्थान् प्रतिपादयति। उक्तञ्च द्रव्यं गुणस्तथा कर्म जातिश्चेतत्रयाश्रया विशेषसमवायश्च पदार्थाः षडिमे मताः। नैयायिकानां षोडशपदार्थानां वैशेषिकाणां सप्तपदार्थेषु अन्तर्भावः तार्किकैरेव प्रदर्शितः। तद्यथा प्रमाणस्य इन्द्रियादेः द्रव्ये व्याप्तिज्ञानस्य गुणे प्रमेयस्य आत्मशरीरेन्द्रियस्वरूपस्य द्रव्ये अर्थस्य गन्धरसरूपस्पर्शशब्दस्वरूपस्य गुणे बुद्धेः गुणे मनसो द्रव्ये
प्रवृत्तेर्गुणे दोषाणाम् इच्छाद्वेषमिथ्याज्ञानस्वरूपाणां रागद्वेषमोहपदप्रतिपाद्यानां गुणे प्रेत्य मृत्वाभावो जननमिति व्युत्पत्त्या मरणोत्तरजन्मत्वं प्रेत्यभावपदप्रवृत्तिनिमित्तं तत्र चरमप्राणशरीरसंयोगध्वंसो मरणम् आद्यशरीरप्राणसंयोगो जन्म तथा च मरणानन्तरं तादृशसंयोगरूपस्य जन्मनः गुणे सुखदुःखसंवेदनरूपस्य मुख्यफलस्य गुणे गौणमुख्यसाधारणजन्यमात्रस्वरूपफलस्यापि द्रव्यादिषु पीडालक्षणस्य दुःखस्य गुणे अन्तर्भावः। अपवर्गस्थो आत्यन्तिकी दुःखनिवृत्तिः। दुःखानि शरीरं षडेन्द्रियाणि षड्विषयाः षड्बुद्धयः सुखदुःखञ्चेत्येकविंशतिः। एतादृश एकविंशतिदुःखानाम् आत्यन्तिकनिवृत्तिः अपवर्गः इति निवृत्तिरूपस्य अपवर्गस्य अभावे अन्तर्भावः। संशयस्य गुणे साध्यतया इच्छा विषयरूपप्रयोजनस्य यथायतं द्रव्यादिष्वन्तर्भावः। साध्यसाधनोभयवत्ता निश्चयविषयस्य दृष्टान्तस्य यथायथं द्रव्यादिषु तत्तत् शास्त्रसिद्धार्थरूपस्य सिद्धान्तस्य द्रव्यादिषु समावेशः। शब्दस्वरूपप्रतिज्ञाद्यन्यतमरूपाणाम् अवयवानां गुणे समावेशः। व्याप्यारोपेण व्यापकारोपस्य तर्कस्य गुणे निर्णयस्य गुणे तत्त्वसोः कथारूपस्य वादस्य गुणे विजिगीषु कथारूपस्य जल्पस्य गुणे स्वपक्षस्थापनाहीनकथारूपवितण्डायाः गुणे समावेशः। एवम् अनुमितितत्कर्णज्ञानान्यतरप्रतिबन्धकज्ञानविषयरूपाणां हेत्वाभासानां यथायथं द्रव्यादिष्वेव निमेषः। अभिप्रायान्तरेण प्रयुक्तशब्दस्य अर्थान्तरं परिकल्प्य दूषणाविधानरूपस्य छलस्य गुणे असदुत्तररूपजाते गुणे निमेषः। पराजयहेतुस्वरूपनिग्रहस्थानानां यथायथं द्रव्यादिष्वन्तर्भावः। निग्रहस्थानानि न्यायदर्शने 22 संख्याकानि सन्ति। तानि प्रतिज्ञाहानिः प्रतिज्ञान्तरं प्रतिरोधः प्रतिज्ञासन्न्यासः हेत्वन्तरम् अर्थान्तरं निरर्थकम् अविज्ञातार्थकम् अपार्थकम् अप्राप्तकालं न्यूनम् अधिकं पुनरुक्तम् अननुभाषणम् अज्ञानम् अप्रतिभा विक्षेपो मतानुज्ञा पर्यनुयोज्योपेक्षणं निरनुयोज्यानुयोगः अपसिद्धान्तः हेत्वाभासाश्च। अत्र हेत्वाभासाश्च इत्यत्र चकारात् दृष्टान्ते साधनवैकल्यादीनां ग्रहणं कार्यम्। अत्रोक्तानां निग्रहस्थानानामपि सप्तपदार्थेष्वेव अन्तर्भावः। विशिष्टप्रतिज्ञातस्य पक्षादेः परित्यागरूपप्रतिज्ञाहानेः अभावे अन्तर्भावः। परोक्तदोषोद्दिधीर्षया पूर्वानुक्तविशेषणविशिष्टतया प्रतिज्ञातार्थकथनरूपस्य प्रतिज्ञान्तरस्य गुणे निमेषः। स्वोक्तसाध्यादिविरुद्ध हेत्वादिकथनरूपप्रतिज्ञाविरोधस्य गुणे समावेशः। प्रतिरोधः एव प्रतिज्ञाविरोधः इत्युच्यते। स्वोक्तसाध्यादेः परेण दूषणे कृते तत्साध्यादेः अपलापरूपस्य प्रतिज्ञासन्न्यासस्य गुणे निमेषः। परोक्तदोषस्य उद्धिदीर्षया पूर्वोक्तहेतुविशेषणातिरिक्तविशेषणयुक्त हेतुकथनरूपस्य हेत्वन्तरस्य गुणे निमेषः। प्रकृते अनपेक्षितस्य कथनरूपस्य अर्थान्तरस्य गुणे समावेशः। अवाचकपदप्रयोगरूपनिरर्थकस्य गुणे अन्तर्भावः। अवाचकवाक्यप्रयोगरूपस्य अविज्ञातार्थकस्य गुणे निमेषः। परिषत्प्रतिवादिबोधानुकूलोपस्थित्यजनकवाक्यप्रयोगरूपस्य अविज्ञातार्थकस्यापि गुणे अन्तर्भावः। परिषत्प्रतिवादिबोधानुकूलोपस्थित्यजनकवाक्यप्रयोगरूपस्य अविज्ञातार्थकस्यापि गुणे अन्तर्भावः। अभिमतवाक्यार्थबोधानुकूल आकाङ्क्षाशून्यपदप्रयोगरूपस्य अपार्थकस्य गुणे समावेशः। समयनिबन्धनविषयीभूतकथाक्रम विपरीतक्रमेण कथनरूपस्य अप्राप्तकालस्य गुणे अन्तर्भावः। यत्किञ्चित् अवयवशून्यावयव्यविधानरूपस्य न्यूनस्य गुणे अन्तर्भावः। अधिकहेत्वाद्यभिधानरूपस्य अधिकस्य गुणे निमेषः। पुनः कथनरूपस्य पुनरुक्तस्य गुणे अन्तर्भावः। परिषदास्त्रिभिरभिहितस्यापि अप्रत्युच्चारणरूपस्य अननुभाषणस्य गुणे अन्तर्भावः। परिषदा विज्ञातार्थस्य वादिना त्रिरभिहितस्यापि
अविज्ञानरूपस्य अज्ञानस्य अभावे अंतर्भावः। उत्तरार्हम् उत्तरयोग्यम् उत्तरार्हं परोक्तं बुद्ध्वापि उत्तरस्य अप्रतिपत्तिरूपायाः अप्रतिभायाः अभावे समावेशः। असंभवत्कालान्तरकार्य व्यासंगमुद्भाव्य कथा त्यागरूपस्य विक्षेपस्य अभावे समावेशः। स्वपक्षे दोषम् अनुधृत्य परपक्षे दोषाभिधानरूपमतानुज्ञायाः गुणे अंतर्भावः। निग्रहस्थानं प्राप्तवतो निग्रहस्थान अनुद्भावनरूपस्य पर्यनुयोज्योपेक्षणस्य अभावे समावेशः। निग्रहस्थानस्य अनवसरे तन्निग्रहस्थानाभिधानरूपस्य निरनुयोज्यानुयोगस्य गुणे अंतर्भावः। कथायां स्वीकृतसिद्धान्तस्य अननुपालनरूपस्य अपसिद्धान्तस्य अभावे अंतर्भावः। दुष्टहेतुरूपाणां हेत्वाभासानां द्रव्यादिष्वन्तर्भावः। तदेवं न्यायदर्शने प्रतिपादितानां षोडशपदार्थानां वैशेषिकाणां सप्तसु पदार्थेषु अंतर्भावः तार्किकैरेव स्वीकृतः। इदानीं बाष्टप्रस्थानरीत्या पञ्चैव पदार्थाः इति विवेचनं। मानमेयोदयग्रन्थे अत्र द्रव्यं गुणः जातिः कर्म इति चत्वारो भावपदार्थाः अभावः पदार्थान्तरमिति आहत्य पञ्चैव पदार्थाः इति निर्णयार्थं प्राभाकराणां तार्किकाणां च पदार्थविभागः संक्षेपेण विवेचितः। तत्र वैशेषिकैः स्वीकृताः न्यायदर्शनेऽपि स्वीक्रियन्ते एव पदार्थाः प्राभाकरैरपि तार्किकस्वीकृतेषु पदार्थेषु विशेषाभावपदार्थो विहाय पंचपदार्थाः स्वीक्रियन्ते एव। अतः द्रव्यं गुणः कर्म सामान्यमिति चत्वारः भावपदार्थाः सर्वेषां वैदिकदार्शनिकानां सम्मताः एवेति तेषां विचारः बाष्टप्रस्थानरीत्या इतः पूर्वम् अत्र कृत एव। इदानीं तार्किकप्राभाकरसम्मतस्य समवायपदार्थस्य विषये तार्किकाणामेव सम्मतस्य विशेषपदार्थस्य विषये शक्तिसंख्यासादृश्यपदार्थानां विषये विवेचनं क्रियते। तत्रापि शक्तिसंख्यापदार्थयोः गुणे अंतर्भावः उच्यते। गुणलक्षणञ्च कर्मभिन्नत्वे सत्यवान्तरजातिमत्वे सति उपादानत्वराहित्यम् अत्र भाट्टमते स्वीक्रियते। अतः संख्यायाः सर्वेषु पदार्थेषु अस्तित्वे स्वीक्रियमाणेऽपि गुणत्वस्य न कोऽपि विरोधः। एवं शक्तेः अपि एतद्गुणलक्षणानुसारेण गुणत्वं संगच्छते। क्लप्तेषु पदार्थेष्वेव अंतर्भावे संभवति सति पदार्थान्तरत्वस्य स्वीकारस्य गौरवात् संख्यायाः शक्तेश्च गुणे एव अंतर्भावयुक्त इति भाट्टानाम् आशयः। सादस्यञ्च तत्त्वान्तरमेव न भवति। गवेगतानां गुणावयवसामान्यानां गविच वर्तमानत्वादेव गवेसादस्य प्रतिपत्तेः संभवात्। तद्भिन्नत्वे सति तद्गतभूयो धर्मवत्वमेव सादृश्यं। गौः गवयेन बहुसदृशः वराहेण तो अल्पसदृश इति अल्पबहुत्वे सादृश्यस्य प्रतीयमाने सादृश्यस्य तत्त्वान्तरत्वे कथं संगच्छते? परिमाणभेदादेव सर्वत्र अल्पबहुत्वव्यवहारो भवति। परिमाणस्य च आधारः द्रव्यमेव भवति। परिमाणगुणाधारो द्रव्यमिति तल्लक्षणात्। न च सादृश्यं द्रव्यमेवास्तु इति वाच्यं। गोत्वसदृशम् अश्वत्वम् इति सामान्येऽपि सादृश्यस्य प्रतीतेः सादृश्यस्य द्रव्यत्वं कथमपि न संभवति, न स्वीक्रियते च केनापि। न च सादृश्याश्रयगतपरिमाणभेदात् अल्पबहुत्वव्यवहारः सादृश्यगतः उपपद्यते इति वाच्यम्। एकस्यैव गोराश्रयत्वात् इयं गौः गवयेन बहुसदृशः वराहेण अल्पसदृशः इति प्रतीतेः सादृश्यस्य तत्त्वान्तरत्वाभावे तु गुणावयवसामान्यानाम् अल्पत्वे अल्पसादृश्यं बहुत्वे च बहुसादृश्यमिति भेदः स्फुटो भवति। अतः धर्मिकल्पनातो वरं धर्मकल्पना इति न्यायेन अयमनेन सदृशः इति व्यवहारस्य गुणावयवसामान्येरेव उपपत्तौ तद्धेतुतया सादस्याख्यस्य तत्त्वान्तरस्य स्वीकारो न युक्तः इति भाट्टानां गूढः विसन्धिः। इदानीं विशेषपदार्थस्य विषये विवेचनं क्रियते। नित्यद्रव्येषु इदमस्माद् भिन्नमिति व्यावर्तकाः विशेषाः तार्किकाणाम् अभिमताः। तेषाम् अयमाशयः। घटः पटात् भिन्नः इति तु घटपटयोः अवयवभेदात् प्रत्यक्षं भवति। निरवयवेषु परमाणुषु भेदः कथं ज्ञायते इति प्रश्ने
तत्तत् परमाणाम् एकः एकः विशेषः अस्ति, अतः परमाणुषु परस्परं भेदः सिद्ध्यते। परमाणूनां भेदादिगतिहेतवो विशेषः इति। तस्य निराकरणम् एवं क्रियते। यथा विशेषः विशेषान्तराद् भिद्यते विशेषान्तरं विनैव, अन्यथा विशेषे एकः विशेषः तत्र अपरः विशेष इत्यनवस्थापत्तिः इति स्वीक्रियते। तथैव परमाणुः परमाण्वन्तराद् भिद्यते विशेषं विनैवेति स्वीक्रियताम्। अतः विशेषकल्पना न प्रामाणिकी। यच्च तार्किकैरनुमानमुक्तं समानजातीयाः समानगुणकार्याः परमाणवः मुक्तात्मानश्च परस्परव्यावर्तकधर्मसमवायिनः द्रव्यत्वाद् घटवदिति तदनुमानं पृथक्त्वेन सिद्धसाध्यत्वान् न युक्तं। किंच परमाणुषु भेदज्ञानं कस्य अपेक्षते न तावत् जीवस्य परमाणूनां दग्गोचराभावात् नापि ईश्वरस्य। तन्मते सर्वज्ञत्वाद् विशेषमन्तरैव परमाणूनां भेदः ईश्वरेण ज्ञायते एवेति स्वीकारे लाघवात्। अतः विशेषः पदार्थे एव नास्ति इति भाट्टानां मतम्। एवं समवायसम्बन्धोऽपि न स्वीकार्यः। अयुतसिद्धानाम् आधार्याधारभूतानाम् इह प्रत्ययहेतुः यः सम्बन्धः स समवायः इति तल्लक्षणम्। अयं सम्बन्धः अवयव अवयविनोः जातिव्यक्त्योः गुणगुणिनोः कर्मद्रव्ययोः स्वीक्रियते। अयं समवायपदार्थः तादात्म्यसम्बन्धेनैव गतार्थः इति भाट्टानां मतं। भाट्टाः अवयव अवयविनोः जातिव्यक्त्योश्च तादात्म्यमेव स्वीकुर्वन्ति। तादात्म्यपि न पुनः पदार्थान्तरम्। भेदसहिष्णु अभेदेव तादात्म्यम्। एवं समवायः स्वीक्रियते चेत् समवायः समवायिनः भिन्नः अभिन्नो वेति विवेचनीयम्। यदि भिन्नस्तर्हि अन्योर्मध्ये कः सम्बन्धः, स यदि समवायः तर्हि पुनस्तेन सह समवायिनः कः सम्बन्धः, पुनस्तेन सह कः सम्बन्धः इति प्रश्नानां समाधानार्थं सम्बन्धानाम् अनवस्था प्रसज्यते। यदि समवायसमवायिनोरभेदः तर्हि समवायसम्बन्धेव न सिद्ध्यते। अतः समवायस्य पृथक् पदार्थान्तरत्वस्य कल्पना व्यर्था। तदेवं पंचैव पदार्थः इति उक्तम्। बौद्धानां पदार्थविभागे मतस्य समीक्षणम्। अत्र बौद्धाः शून्यमेव परमार्थं दृश्यप्रपञ्चः क्षणिकः साम्प्रतिक एव। अतः पदार्थानां विभागविचारः शशविषाणवृत्तान्ततुल्यः एवेति पदार्थविभागस्योपरि आक्षेपं कुर्वन्ति। अत्रोच्यते सोऽयं घटः इत्यादि प्रत्यभिज्ञया जगतः स्थायित्वे गम्यमाने बाधकप्रमाणमन्तरा शून्यं मिथ्या क्षणिकम् इति वक्तुं न युक्तं। जगत् शून्यमित्यपि प्रमाणेन हि वक्तव्यं। तत्प्रमाणं शून्यं न वेति विकल्पे तद्यदि शून्यात्मकं तेन शून्यमिति न सिद्ध्येत। तद्यदि न शून्यं तर्हि तद्वज्जगदपि सत्यमेवेति स्वीक्रियताम् इति तन्मतस्य युक्तियुक्तत्वं नास्ति इति गम्यते। बौद्धाः चत्वारः परस्परम् एकः एकस्य मतं खण्डयति। सर्वं क्षणिकमिति सर्वैरपि बौद्धैः स्वीक्रियते। अतः तस्य प्रत्यभिज्ञया भादे सर्वेषां बौद्धानां मतानां खण्डनं स्वतः एव भवति। बौद्धानां चातुर्विध्यं मानमेयोदे एवमुक्तं। मुख्यो माध्यमिको विवर्थमखिलं शून्यस्य मेने जगत् योगाचारमते तु सन्ति मतयः तासां विवर्तोऽखिलः अर्थोऽस्ति क्षणिकस्त्वसावनिमितो बुद्धेति सौत्रान्तिकः प्रत्यक्षं क्षणभङ्गुरञ्च सकलं वैभाषिको भाषते। तदेवं बौद्धमतस्य युक्तत्वात् ब्रह्मसत्यं जगन्मिथ्या इति मतस्यापि तत्समानत्वात् अयुक्तत्वात् द्रव्यादि पंचपदार्थैः विभक्तमिदं जगत् सत्यमिति सिद्धम्। इदानीम् एतावता विचारितस्य पदार्थजातस्य सारः प्रतिपाद्यते। अत्र पाठे अस्माभिः अभावपदार्थः कः इति विचारितः। अभावपदार्थः प्राभाकरमतं विहाय सर्वैरपि वैदिकदार्शनिकैः स्वीक्रियते। तत्र न्यायदर्शने सप्तपदार्थमध्ये अभावपदार्थः स्वीकृतः, वैशेषिकैरपि स्वीकृतः। यद्यपि सांख्यदर्शने अभावपदार्थः न स्वीक्रियते सत्कार्यवादिभिः योगदर्शनेपि, परन्तु मीमांसकैः अभावपदार्थः स्वीक्रियते एव। तत्र मीमांसकानां मध्ये प्राभाकराः
अभावस्य पदार्थत्वं न स्वीकुर्वन्ति। तेषां मते भूतलमेव घटाभावस्य विषयभूतम्, अतः भूतले घटाभाव इत्यत्र नास्ति इति तन्मतम्। अत्र अभावस्य अनङ्गीकारे वस्तूनां साङ्कर्यं स्यात्। घटः पटो नास्ति, पटः घटो नास्ति इति वस्तूनाम् असाङ्कर्यम् अभावस्वीकारे एव भवति इति अभावपदार्थस्य आवश्यकता अस्ति इति विचारः कृतः। तदनन्तरं पदार्थाः कति सन्ति इति विचारपूर्वकं पदार्थाः पञ्च एव सन्ति। पञ्च एव पदार्थाः युक्ताः। प्राभाकराणाम् अष्टपदार्थाः इति यन्मतं तन्मतम् अपाकृतम्। एवमेव नैयायिकानां मते समवायपदार्थः विशेषपदार्थः इति पदार्थद्वयं यत् स्वीक्रियते तस्यापि निराकरणं कृतं। पञ्चेव पदार्थः इति युक्तम् अतिरिक्तपदार्थकल्पने गौरवम् इति प्रतिपादितं। तदनन्तरं बौद्धानाम् आक्षेपस्यापि खण्डनपूर्वकं जगदिदं सत्यमेव, अतः पदार्थ प्रमाणभेदेन प्रमाणप्रमेयभेदेन वा जगतः द्वैविध्यं स्वीकृतम्। अतः अत्र मानवीयग्रन्थे प्रमाणविचारः प्रमेयविचारः इति विचारद्वयं कृतमस्ति। एतत् प्रयोजनवदेव इत्यपि प्रतिपादितं। तदेवं ग्रन्थस्य उपसंहारः भागद्वयेन कृतः। प्रथमभागे प्रमाणनिरूपणं कृतं, द्वितीयभागे प्रमेयनिरूपणं कृतम्। एवम् आहत्य पञ्चैव पदार्थाः षट् प्रमाणानि अस्मिन् ग्रन्थे निरूपितानि इत्युक्त्वा विरमामि। सर्वेभ्यो धन्यवादः। नमो नमः।